तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदोऽपि अथर्वणः अङ्गैश्च सहिताः सर्वे कलशान्तु समाश्रिताः आयान्तु शिवपूजार्थं पुरिदक्षयकारकाः गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। ध्यायेत् चैतन्यमात्मानं सर्वज्ञं सर्वकारणं व्याघ्रचर्माम्बरधरं नीलग्रीवं सुलोचनं श्रीसाम्ब सदाशिवं ध्यायामि। आवाहयेत् उमाकान्तं सद्यो जातादिमन्त्रकैः मुक्ताप्रवालसंयुक्तं तप्तजाम्बूपरिष्कृते उपविष्टम् उमाकान्तं स्फाटिके वृषवाहने गंगाधरं चन्द्रमौळिं व्यालयज्ञोपवीतिनं श्रीसाम्ब सदाशिवम् आवाहयामि। अनेकरत्नसंयुक्तं मुक्तामणिविभूषितं ध्यात्वा तेनैव रूपेण आसनं परिकल्पये श्रीसाम्ब सदाशिव।